स्वाहा शीघ्रमरिष्टनिवारणं कुरु कुरु शाम्बरीकृण्ठ स्वाहा शारिका भेदा महामाया पूर्णम् आयुः कुरु हेमवती मूलं रक्षा कुरु चामुण्डाय्यै देव्यै शीघ्रं विघ्नं सर्वं वायुकपीत्तरक्षां कुरु मन्त्र तन्त्र यन्त्र कवच ग्रह नडतर पूर्व जन्म दोष नडतर यस्य जन्म दोष दोष नडतर नडतर मातृ पितृ दोष नडतर मारण मोहन उच्चाटन वशीकरण भूत प्रेत पिशाच जात भूतप्रेतपिशाच जातजादूटोनाशमनं कुरु सन्ति सरस्वत्यै कण्ठिका देव्ये विक्षिप्त विक्षिप्तशमणं महान् ज्वर क्षयं कुरु स्वाहा सर्वसामग्रिभोगं सप्तदिवसं देहि देहि रक्षां कुरु क्षणक्षण अरिष्टं निवारणं दिवसप्रतिदिवसदुःखहरणं मङ्गलकरणम् कार्यसिद्धिं कुरु कुरु हरि ओं श्रीरामचन्द्राय नमः हरि ओं भूर्भुवः स्वः चन्द्रतारानवग्रहशेषनागपृथ्वीदव्यै आकाशस्य सर्वारिष्ठनिवारणं कुरु कुरु स्वाहा ॐ ऐं ह्रीं श्रीं वटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा ॐ ऐं ह्रीं क्लीं श्रीवासुदेवाय नमः भैरवाय आपदुद्धारणाय मम रक्षां कुरु कुरु स्वाहा ॐ ऐं ह्रीं क्लीं श्रीविष्णुभगवान् मम अपराधक्षमा कुरु कुरु सर्वविघ्नं विनाशय मम पूर्णं कुरु कुरु स्वाहा ॐ ऐं ह्रीं क्लीं श्रीबटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा ॐ ऐं ह्रीं क्लीं श्रीं ॐ ॐ श्री दुर्गादेवी सहिता रुद्रदेवता कालभैरवसः वटुकभैरवाय हनुमानसः मकरध्वजाय आपदुद्धारणाय मम सर्वदोक्षश्रमाय कुरुकुरु सकलविघ्नविनाशाय मम शुभमाङ्गलिककार्यसिद्धिं कुरु कुरु स्वाहा एष विद्यामहात्म्यं च पुरा मया प्रोक्तं ध्रुवं शमकृतो तु हन्ते तान् सर्वाश्च बलिदानवाः यपुमान पठते नित्यम् स्तोत्रं नित्यात्मना तस्य सर्वान् हि सन्ति यत्र दृष्टिं गतं विषम् अन्यदृष्टिविषं चैव न देयं सङ्क्रमे ध्रुवं सङ्ग्रामे धारयित्तं वे उत्पाता च विसंशयः सौभाग्यं जायते तस्य परमं नात्र संशयः द्रुतं सद्यं जयस्तस्य विघ्नस्तस्य न जायते किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदा लभते नात्र सन्देहो नान्यथा वचनं भवेत् ग्रहीतो यदि वा यतं बालानां विविधैरपि शीतं समुष्णतां याति उष्णः शीतमयो भवेत् नान्यथा श्रुतये विद्या पठति कथितं मया भोजपत्रे लिखितयन्त्रं गोरोचनमयेन च इमां विद्यां शिरो सर्वरक्षा करोतु मे पुरुषस्सवाथवा नारी हस्ते बध्वा विचक्षणः विद्रवन्ति प्रणशयन्ति धर्मस्तिष्ठति नित्यशयः सर्वशत्रुरधो यान्ति शीघ्रं ते च पलायनम् इति श्रीभृगूरिषिकृतं सर्वारिष्टनिवारं स्तोत्रं सम्पूर्णम्